Adit itu dia itu kalau tahu orang dia buat waret, gigi lagi. Kalau tinggal kan, kalau dia kecil kali banget, ibu ini, kali ini, adit kalau ini, ibu ini jadi tinggal sama sih. Kantor dulu mandi saya mau. Saya ada kita nih. Mau. देवहितयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ करे ओम महः ओम जनः ओम तपः ओम सत्यं ओम तत्सवितुर्वरेण्यं ना जोई लो थोड़ो चा पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य जतकामः पुष्पानादाय दीपदेवी दीपज्योतिर्नमस्तेस्तु दीपज्योतिर् विष्णु शक्ति समुत्पन्ने शंखवर्णे महीतले संपन्ने भूमि देवी नमोस्तु धनुर्धरायै विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात् ॐ भूताय अपसरपन्तु ते भूता ये भूता भुवि संस्थिताः ये भूता विघ्नहर्तारस्ते नश्यन्तु शिवाज्ञया अपक्रामन्तु भूतानि पिशाचाः सर्वतो दिशं क्षुविकीर्य वामपादेन त्रिवारं भूमिं पुरन्दराभ्यां नमः श्रीसीतारामाभ्यां नमः श्रीराधाकृष्णाभ्यां नमः दुर्गायै नमः ॐ गणपतये नमः क्षेत्रपालाय नमः ॐ वास्तुपुरुषाय नमः ॐ सनकादियोगिभ्यो नमः सर्वेभ्यो देवेभ्यो नमः ॐ सर्वाभ्यो देवताभ्यो नमः दास्य श्री भगवतो महापुरुषस्य विष्णोराज्ञया वर्तमानस्य आद्य ब्रह्मणः पदार्थे श्रीहरेः श्वेतवाराहकल्पे सप्तमवैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमचरणे भूर्लोके जम्बूद्वीपे भारतवर्षे चरप्रदेशे भरतखण्डे शताब्दे मेरोः दक्षिणे पार्श्वे साप्रमत्याः पश्चिमे तटे नर्मदायाः उत्तरे तीरे गुजरातराज्ये गांधीनगर ग्रामे मालवा नामके ग्रामे प्रभवादि षष्ठी संवत्सराणां मध्ये श्री द्व्यशीत्युत्तर द्विसहस्रनामे विक्रमाब्दे सिद्धार्थी नाम संवत्सरे उत्तरायणे ऋतौ मासानाम् उत्तमे मासे माघ मासे शुक्ले पक्षे अद्य तृतीयोत्तर त्रयोदश्योत्तर चतुर्दश्यायां शुभपुण्यतिथौ वासरः वासरस्तु स्थिरवासयुक्तायां पुनर्वसु नक्षत्रयुक्तायां विष्कम्भयोगे तैत्तुलकर्णे मिथुन राशि स्थिते श्री चंद्रे मकर राशि स्थिते श्री सूर्ये शुभ नक्षत्र शुभ योग शुभ कर्ण एवं गुण विशेषेण विशिष्टाया अस्यां शुभ पुण्य तिथौ श्री भगवद्गीता भगवत्कैंक
कैङ्कर्यरूपम् आत्मनः वेदाय मातुः अर्पदा मातुः प्रीत्यर्थम् आत्मनः नामनक्षत्रनामराजौ जातस्य समेषां सर्वेषां बालवाग्रामनिवासप्रतिनिधिभूतानां यजमानानां ब्राह्मणानां च गोत्रोत्पन्नः वदन्तु समेषां सर्वे भारद्वाजगोत्रोत्पन्नः सपरिवारः यशनामधेयः माण्डव्यगोत्रोत्पन्नः सपरिवारः जयनामधेयस्य गौतमगोत्रोत्पन्नस्य सपरिवारस्य ध्रुवलनामधेयस्य समेषां सर्वेषां अभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थं भूत भविष्य वर्तमानकालीन सर्वारिष्टनिवारण पुरस्सरं सर्वाव्या सद्बुद्धिप्राप्तलक्ष्मी प्राप्त्यर्थं प्राप्तलक्ष्म्याः पुत्रपौत्रादिवंशपर्यन्तसंरक्षणार्थं सुवर्णवृष्टिप्राप्त्यर्थं प्राप्तेन च ऐश्वर्ये आदित्यादीनां नवानां ग्रहाणां ये ये ग्रहाः शुभेतरस्थानेषु स्थिताः येषां ग्रहाणां शुभवेतादशस्थानस्थितफलावाप्त्यर्थं ये ये ग्रहाः शुभस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त अतिशयविधफलावाप्त्यर्थं समेषां सर्वेषां यजमानानां जन्मनक्षत्रजन्मराशिवशात् नामनक्षत्रनामराशिवशात् भावग्रहवशात् गोलग्रहवशात् योनौषः सवजनीदानीं नाक्षत्रदशामार्गेण वर्तमानक्रूरमहादशायां क्रूरान्तरभुक्तिवशात् यदनिष्टं समजनितजनिष्यमानग्रहचारपीडापरिहारपूर्वकं दीर्घायुष्य दीर्घानन्दाद्यभिवृद्ध्यर्थं उत्तरोत्तराभिवृद्ध्यर्थं मेभिः ब्राह्मणैः सह परिवाजनैः सह ग्रामजननिवासिभिः सह अद्य श्वः अर्बुदा मातुः वेदाय मातुः तृतीयपाठोत्सवाङ्गत्वेन ध्यानावाहनादि षोडशोपचारपूजाराधनपूर्वकं मातुः अर्बुदा मातुः वेदाय मातुः चतुर्वेदपारायणपूर्वकं महाभिषेकाख्यं कर्म नवार्णमन्त्रस्य पुरश्चरणाख्यं कर्म साङ्गोपाङ्गं तदङ्गत्वेन तस्य अग्निस्थापनं मण्डलाराधनाख्यं कर्म साङ्गोपाङ्गमहं करिष्ये तदङ्गत्वेन शान्त्यर्थं पुष्ट्यर्थं तुष्ट्यर्थं मण्डपशुद्ध्यर्थं परिकरशुद्ध्यर्थं कूपशुद्ध्यर्थं भाण्डशुद्ध्यर्थं सर्वोपकरणशुद्ध्यर्थं स्वस्ति पुण्याहवाचनम् अभ्युदय पुण्याहवाचनं च करिष्ये एतत् सर्वाङ्गत्वेन निर्विघ्नतादिसिद्ध्यर्थं महागणपतेः हनूमतः ध्यानावाहनादि षोडशोपचारपूजाराधनाख्यं कर्म करिष्ये प्रियतां भगवान् वासुदेवः भगवानेव स्वनियां यस्वरूपस्थिति प्रवृत्तिस्वशेषतैकरसेन नेहात्मनागर्त्रा स्वकीयैश्च देहेन्द्रियान्तःकरणैः स्माराधन एकप्रयोजनाय परमपुरुषः सर्वशेषे स्वस्मै स्वप्रीतये स्वयमेव इदं निखिलं साङ्गोपाङ्गं पूजाराधनाख्यं कर्म कारयितुमुपक्रमते प्रियतां भगवान् वासुदेवः परमेश्वरी ॐ भूर्भुवः स्वः गन्धाक्षतपुष्पानादाय गणपतिं ध्यायेत् ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिभिः सीदसादनम् वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विघ्नहर्त्रे श्रीमन्महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि ॐ भुः महागणपतिमावाहयामि भुवः महागणपतिमावाहयामि सुवः महागणपतिमावाहयामि ॐ भूर्भुवः सुवः सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः आवाहयामि स्थापयामि सम्पूजयामि आसनाद्य
आसनाद्युपचारैः पूजयेत् आवाहितो भव सन्निहितो भव सन्निरुद्धो भव अवगुण्ठितो भव मृदिकर्णो भव सुप्रसन्नो भव वरदो भव व्याप्तो भव क्षमस्व सान्निध्यं कुरु कुरु स्वाहा स्वामिं देव जगन्नाथ देव देव जगत्पते सर्वदा प्रीतिभावेन कुम्भेऽस्मिन् सन्निधिं कुरु कुम्भेऽस्मिन् सन्निधिं कुरु अत्र आगच्छ कुम्भेऽस्मिन् सन्निधिं कुरु अत्र आगच्छ सान्निध्यं कुरु कुरु स्वाहा आसनाद्युपचारैः पूजयेत् रम्यं सुशोभनं दिव्यं सर्वसौख्यकरं शुभम् आसनं च मया दत्तं ग्रहाणगणनायक विघ्नहर्ते श्रीमन्ते विघ्नहर्ते श्रीमन्महागणाधिपतये नमः पादारविन्दयोः इदं पाद्यजलं समर्पयामि हस्तयोः इदमर्घ्यं गन्धपुष्पफलान्वितं सहिरण्यं ददाम्यर्घ्यं ग्रहाणगणनायक विघ्नहर्ते अधिपतये नमः मुखारविन्दे शुद्ध आचमनीयजलं च समर्पयामि अथ प्रोक्षणम् ॐ एकदन्तं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो ग्रादपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलगो यश्री वरवरदमूर्तये नमः महागणाधिपतये नमः सौभाग्यस्नानं समर्पयामि वस्त्रोपवस्त्रं समर्पयामि अथ यज्ञोपवीतं नवभिस्तन्तुभिर्युक्तं त्रिगुणं देवतामञ्चरदनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यता ग्रहाणगणनायक भूर्भुवस्सुवः विघ्नहर्त्रे श्रीमन्महागणाधिपतये नमः कालोद्भवानि सुगन्धिनि कुसुमानि च समर्पयामि अथ सौभाग्यद्रव्याणि अबीरं च गुलालं च चुवाचन्दनमेव च सिन्दूरेण समायुक्तं सौभाग्यं प्रतिगृह्यताम् विघ्नहर्त्रे श्रीमन्महागणाधिपतये नमः समस्तसौभाग्यपरिमलपत्रपुष्पाणि समर्पयामि अंकुरैर्पूजये दुर्वाङ्कुरैः अथ नाम पूजाराधनम् ॐ श्रीमन्महागणाधिपतये नमः ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः विघ्नविनाशिने नमः ॐ गणाध्यक्षाय नमः धूम्रकेतवे नमः ॐ भालचन्द्राय नमः ॐ गजाननाय नमः ॐ श्रीमन्महागणाधिपतये नमः सिद्धिबुद्धिसहिताय महागणाधिपतये नमः नाम पूजाराधनं समर्पयामि दिव्यधूपमाघ्रापयामि श्रीमन्महागणाधिपतये नमः धूपमाघ्रापयामि भूतान्ते प्रत्यक्ष दीपकं सन्दर्शयामि ॐ उद्दीप्य स्वजातवेदोपघ्नन्निररतिं गणाधिपतये नमः प्रत्यक्षदीपकं सन्दर्शयामि करं प्रक्षाल्य नैवेद्यं पुरतो निधाय सत्यं वर्तेन परिषिञ्चामि अमृतोपस्तरणमशे स्वाहा नानाविध फलोपहार शुष्कफलानि निवेदयामि नमः स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा कृपया परिगृह्यताम् मध्ये अमृतपानीयं समर्पयामि आचारं ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा पोषणं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि मुखारविन्दे शुद्ध आचमनीयजलं च समर्पयामि निवेदित पञ्चभक्ष परमान्नं रसपूरितं फलाष्टकं प्रसादीकरोमि अथ पूताम्बूफलम्
पूगीफलं महद्दिव्यं नागवल्लीदलैर्युतं तैलादिचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम् श्रीमन्महागणाधिपतये नमः पूगीफलताम्बूलं समर्पयामि अथ स्वर्णपुष्पदक्षिणा हिरण्यगर्भगर्भस्थं हेमबीजं विभावसो अनन्तपुण्यफलदं शतशान्तिं प्रयच्छ मे श्रीमन्महागणाधिपतये नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरवरदमूर्तये नमः कर्पूरनीराजनं समर्पयामि पुष्पैर्देवाभिवन्दनं हस्तैर्देवाभिवन्दनं निजकल्याणाय आत्माभिवन्दनं करं प्रक्षाल्य हस्ते मन्त्रपुष्पाण्यागाय ॐ राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु वेदाय वैश्रवणाय महाराजाय नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि अथ प्रार्थयेत ॐ लक्ष्मीं तनोतु मितरामितरानपेक्षम् अङ्घ्रिद्वयं निगमशाकिशिखा प्रवालं हैलम्बमं बुरुहडम्बरचौर्यनिघ्नं विघ्नाद्विभेदशतधारधुरन्धरं नः गजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे विघ्नहर्त्रे श्रीमन्महागणाधिपतये नमः प्रार्थना पुष्पाञ्जलिं समर्पयामि जलमादाय कृतेन अनेन पूजा आराधनेन आवाहितः सिद्धिबुद्धिसहितः श्रीमन्महागणाधिपः प्रीयतान्न मम तत्सर्वं श्रीगणपत्यर्पणमस्तु गजानन गणपति महाराजनी जय अथ भूमिं स्पृशेत् ॐ महीद्यौः पृथिवी च नैवै यज्ञं विमिक्षताम् विवृतान्नो भरीमभिः ॐ ओषधयः संवदन्ते सोमेन सह राज्ञाः यस्मै करोति ब्राह्मणस्तगुं राजन्वारयामसि आजीद्रकलशं मह्यर्धारापयस्वत्यात्मा विशन्विः समुद्रमिव सिन्धवः सामा सहस्र आपज प्रजया पशुभिस्तः पुनर्मा विशदाद्रैः ॐ तन्तुं तन्वन्नगसो भानुमन्मिः ज्योतिष्पथो रक्षधिया कृतान् अनुल्पणं वयतजो गुवामपो मनुर्भवजनया दैव्यं जनम् ॐ आकलशेषु धावति पवित्रे परिषिच्यते यज्ञेषु वर्धते ॐ स्योना पृथिवी भवान् वृक्षरानिवेशनी यच्छानः सर्वसप्रथाः ॐ काण्डात् प्ररोहन्ते पुरः परि एवानो दूर्वे प्रतनुसहस्रेण शतेन च अश्वत्थेवो निषदनं पर्णेवो वसति प्रदाः गोपाज इत्किलासथ यत्सनवथ पूरुषमो चतः प्रियमेधासो अर्चतः अर्चन्तु पुत्रका उत पुरन्धिस्न्यमर्चो गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्गरीषिणीः ईश्वरी गुं सर्वभूतानां तामिहोपह्वये श्रियं पूर्णादर्विपरापत सुपूर्णा पुनरापत वस्रेम विक्रीणावहाविषमूर्च्छकुं शतक्रतो तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविद्भिः अहेडमानौ वरुणे हवोद्धर्षगुं समान आयुः प्रमोषी येषु कलशेषु वरुणम् आवाहयिष्यति ॐ भूः वरुणमावाहयामि ॐ भुवः वरुणमावाहयामि ॐ सुवः वरुणमावाहयामि ॐ भूर्भुवः सुवः वरुणान्तर्यामिनं भगवन्तं पुण्डरीकाक्षं श्रीमन्नारायणम् आवाहयामि स्थापयामि सम्पूजयामि लं खं
यं ब्रह्मं पंचोपचार पूजाराधनं समर्पयामि अनेन पंचोपचार पूजा आराधनेन आवाहितः अपां पतिवरुणः प्रीयतां मम कलशं स्पृष्ट्वा ऋग्वेदोऽथयजुर्वेदः सामवेदोऽह्यथर्वणः गङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु देवपूजार्थं दुरितक्षयकारकाः नर्मदे सिन्धु कावेरी तीर्थेऽस्मिन् सन्निधिं कुरु गङ्गाद्यानि सर्वाणि तीर्थानि यत्र सन्ति कल्याणि तीर्थानि यत्र सन्निहितानि सन्तु अञ्जलिं बद्ध्वा देवताः भावयेत ॐ मातृदेवो भव ॐ पितृदेवो भव ॐ आचार्यदेवो भव शिवापस्सन्तु ॐ गन्धः सुगन्धः पान्तु ॐ अक्षताः अक्षतञ्चारिष्टञ्चास्तु ॐ पुष्पाणि सौमनस्यमस्तु ॐ गर्भाः सुगर्भाः पान्तु ॐ दक्षिणाः स्वस्ति दक्षिणाः पान्तु बहुधार्यञ्च पुण्यं वर्धताम् कृत्वा सर्ववेदयज्ञक्रियाकरणकर्मारम्भाः शुभाः शोभनाश्च प्रवर्तन्ते अहमोङ्कारादिं कृत्वा भवद्भिरनुज्ञातः पुण्यं पुण्याहं वाचयिष्ये वाच्यताम् बृहस्पतिरुक्थामदानि सकं सचत् विश्वे देवासो कोक्तवाचः प्रतिमाकर्माणाहिगं सेवमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवलिष्यामि मधुमतिशान्ति शान्ति उपोत्थाय उत्तरकलशमादाय पुष्टिरस्तो पुष्टिरस्तो विघ्नमस्तो आयुष्यमस्तो आरोग्यमस्तो शिवं कर्मास्तो धर्मसिद्धिरस्तो इष्टसम्पदस्तो पुत्रसम्पदस्तो सरस्वती सम्पदस्तो आहारभिवृद्धिरस्तु ॐ यत्पुण्यं नक्षत्रं गच्छेत यत्र जगन्यं पश्येत तावति कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते तानि वा एतान्यमन् नक्षत्राणि यान्येव देव नक्षत्राणि तेषु कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते मह्यं सह कुटुम्बिने ॐ पुण्याहम् ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ अष्टौ देवा वसवः सौम्यासः चतस्रो देवीरजराश्रविष्ठाः ते यज्ञं पान्तु रजतः परस्तात् संवत्सरेण अमृतद्विस्वस्ति मह्यं समृम्पिणे महाजनान् नमस्कुर्वाणाय आशीर्वचनमपेक्षमान् मित्रं देवं मित्रधेयन्नो अस्तु अनुराधां हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः त्रीणि त्रीणि वै देवानां वृद्धानि त्रीणि छन्दागुं सेत्रे सवनानि त्रय इमे लोकाः हृद्यामेव तद्वीर्यादेषु लोकेषु प्रतिष्ठति मह्यं सामुडिम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनमेक्षमाणाय अद्य करिष्यमाणा साङ्गो ब्रवन्तो वृद्ध्यता वृद्धिं भवन्तो ब्रवन्तो वृद्ध्यता शुक्राङ्गारकबुध बृहस्पति शनैश्चर राहु केतु आदित्य पुरोगाः सर्वे ग्रहाः प्रीयन्ता पक्वदेवताः प्रीयन्ता अनाम्नः तेषु प्रजापतिः प्रीयता श्री अर्बुदा माता प्रीयता श्रीवेराजि माता प्रीयता स्वप्नाः शिवः
भवन्तु आयुषोऽभिवृद्धिरस्तु आयुषोऽभिवृद्धिरस्तु शिवगुं शिवमस्तु सर्वग्रह सद्गुस्थित्यमस्तु सत्याः एताः आशिषस्सन्तु बहिर्देशे अरिष्टनिरसनमस्तु यत् पापं तत्प्रतिहतमस्तु यच्छ्रेयस्तदस्तु उत्तरे कर्मण्यविघ्नमस्तु उत्तरे उत्तरोत्तराहार्याः शुभाः सम्पद्यन्ताम् नक्षत्रमुहूर्तदिग्देवताश्च प्रीयन्ताम् अन्योन्यं सद्विश्राव्य जलं पात्रान्तरे नीय तत्र इन्द्रियेण श्रियेयससे बलायाभिषिञ्चामि ॐ चरणं पवित्रं विगतं पुराणय्येन भूतस्तवितुष्कृतानि तेन पवित्रेण शुद्धेन पूताः अतिपाप्मानमरातिन्तरेम शान्तिः पुष्टिस्तुष्टिश्चास्तु भद्रं नो अभिवादय मनः ॐ भूर्भुवः सुवो भूर्भुवः सुवो भूर्भुवः सुवः पुष्पाक्षतानादाय लम्भव्यं रङ्गम् उत्तरपूजनार्थं पञ्चोपचारपूजाराधनम् समर्पयामि कृतेन अनेन पूजा आराधनेन आवाहितः अपां पतिवरुणः प्रीयतान्न मम विसर्जयेत नेत्रे कर्णे च उदकस्पर्शः करं प्रक्षाल्य पूजयामि भूर्भुवस्सुवः विजयायै नमः विजयाम् आवाहयामि स्थापयामि सम्पूजयामि भूर्भुवस्सुवः जयायै नमः जयाम् आवाहयामि स्थापयामि सम्पूजयामि भूर्भुवस्सुवः देवसेनायै नमः देवसेनाम् आवाहयामि स्थापयामि सम्पूजयामि भूर्भुवस्सुवः स्वधायै नमः स्वधाम् आवाहयामि स्थापयामि सम्पूजयामि भूर्भुवस्सुवः स्वाहायै नमः स्वाहाम् आवाहयामि स्थापयामि सम्पूजयामि भूर्भुवस्सुवः मातृभ्यो नमः मातृम् आवाहयामि स्थापयामि सम्पूजयामि भूर्भुवस्सुवः लोकमातृभ्यो नमः लोकमातृम् आवाहयामि स्थापयामि सम्पूजयामि ॐ भूर्भुवस्सुवः धृत्यै नमः धृतिम् आवाहयामि स्थापयामि सम्पूजयामि भूर्भुवस्सुवः पुष्ट्यै नमः पुष्टिम् आवाहयामि स्थापयामि सम्पूजयामि भूर्भुवस्सुवः तुष्ट्यै नमः पुष्टिम् आवाहयामि स्थापयामि सम्पूजयामि भूर्भुवस्सुवः कुलदेवतायै नमः कुलदेवताम् आवाहयामि स्थापयामि सम्पूजयामि ॐ भूर्भुवस्सुवः श्रियै नमः श्रियम् आवाहयामि स्थापयामि सम्पूजयामि ॐ भूर्भुवस्सुवः मातृदेवताभ्यो नमः आवाहिताः भवन्तु संस्थिताः भवन्तु सन्निरुद्धाः भवन्तु अवगुण्ठिताः भवन्तु प्रतिकर्णाः भवन्तु सुप्रसन्नाः भवन्तु वरदाः भवन्तु व्याप्ताः भवन्तु ॐ भूर्भुवस्सुवः सकटेशगौर्याद्यावाहित मातृभ्यो नमः आवाहयामि स्थापयामि सम्पूजयामि तत्कलशे अग्रिम पूजयामि धृतराष्ट्रायै नमः धृतराष्ट्राम् आवाहयामि स्थापयामि सम्पूजयामि ॐ काकतुण्डिकायै नमः काकतुण्डिकाम् आवाहयामि स्थापयामि पूजयामि उष्ट्रग्रीवायै नमः उष्टग्रीवाम् आवाहयामि स्थापयामि पूजयामि हयग्रीवायै नमः हयग्रीवाम् आवाहयामि स्थापयामि पूजयामि ॐ वाराह्यै नमः वाराहीम् आवाहयामि स्थापयामि पूजयामि ॐ शरभाननायै नमः शरभाननम् आवाहयामि स्थापयामि पूजयामि ॐ उलूटिकायै नमः उलुलिकाम् आवाहयामि स्थापयामि पूजयामि ॐ शिवारावायै नमः शिवारावाम् आवाहयामि स्थापयामि पूजयामि ॐ मयूर्यै नमः मयूरीम् आवाहयामि स्थापयामि पूजयामि
पूजयामि विकटाननायै नमः विकटाननाम् आवाहयामि स्थापयामि पूजयामि अष्टवक्रायै नमः अष्टवक्राम् आवाहयामि स्थापयामि पूजयामि कोटराक्ष्यै नमः कोटराक्षाम् आवाहयामि स्थापयामि पूजयामि कुब्जायै नमः कूजाम् आवाहयामि स्थापयामि पूजयामि विकटलोचनायै नमः विकटलोचनाम् आवाहयामि स्थापयामि पूजयामि शुष्कोदर्यै नमः शुष्कोदरीम् आवाहयामि स्थापयामि पूजयामि ललज्जिह्वायै नमः ललज्जिह्वाम् आवाहयामि स्थापयामि पूजयामि पदंष्ट्रायै नमः पादंष्ट्राम् आवाहयामि स्थापयामि पूजयामि समर्पयामि पादारविन्दयोः इदं पाद्यम् उष्णोदकं निर्मलं च सर्वसौगन्धसंयुतम् पादप्रक्षालनार्थाय दत्तं ते प्रतिगृह्यताम् पादारविन्दयोः इदं पाद्यजलं समर्पयामि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमान् प्रचोदयात् हस्तयोः इदम् अर्घ्यजलं समर्पयामि ॐ सर्वतीर्थसमायुक्तं सुगन्धिं निर्मलं जलम् आचम्यतां मया दत्तं ग्रहाण परमेश्वर भूर्भुवस्सुवः मुखारविन्दे शुद्ध आचमनीयजलं समर्पयामि अथ प्रोत्थानं चरणं पवित्रं विगतं पुराणय्येन भूतस्तदति दुष्कृतानि तेन पवित्रेण शुद्धेन पूताः अधिकात्मानमरातिन्तरेम लोकस्य द्वारमर्चिमत्पवित्रं ज्योतिष्मद्भ्राजमानं महस्वद अमृतस्य धारा बहुधा दोहमानं जरणन्नो लोके स्वधितां दधातु ॐ भूर्भुवस्सुवः सर्वाङ्गीणस्नानं समर्पयामि स्नानानन्तरमाचमनीयजलं च समर्पयामि युवासुवासाः परिवीतहागात् सौश्रेयान् भवति जायमानः धीरासः कवय उन्नयन्ति साधयो मनसा देवयन्तः भूर्भुवस्सुवः वस्त्रोपवस्त्रे समर्पयामि याचमनीयजलं च समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीते समर्पयामि आचमनीयजलं च समर्पयामि गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गरीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियं अर्चनः प्रार्चनः प्रियमेधासो अर्चतः अर्चन्तु पुत्रकाम् उत पुरन्धिष्ण्यवर्चत पुष्पवतीः प्रसोवतीः फलिनीलफलाः सुवा इव सचित्वरेर्वीरुदः पारयिष्णवः ओषधयः संवदन्ते सोमेन सह राज्ञाः यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसि समस्तसौभाग्यपरिमलपत्रपुष्पाणि समर्पयामि दिव्यधूपमाघ्रापयामि ॐ धूरसी धूर्वधूर्वन्दन् धूर्वनयोस्मान् धूर्वतिगन्धोर् वयं धूर्वावः वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् भूर्भुवस्सुवः धूपः धूपमाघ्रापयामि दीपकं च सन्दर्शयामि दीप्य स्वजातवेदोपघ्नन्निरतिं मम अशोकश्च मह्यमामह जीवनं च दिशो दश राज्यन्दवर्ति संयुक्तं वह्निना योजितं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यतिमिरापः सुमः विघ्नहर्त्रे श्रीमन्महागणाधिपतये नमः आवाहितेभ्यो देवेभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमः हं हनुमते नमः धूपदीपं समर्पयामि नैवेद्यं निवेदयामि पुरतस्थापितनानाविधफलोपहारद्रव्याणि निवेदयामि काश्मीरफलं नारङ्गफलं कदलीफलं द्राक्षाफलं निवेदयामि अनानसफलं निवेदयामि नमः स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय
स्वाहा ॐ ज्ञानाय स्वाहा उदानाय स्वाहा ॐ समानाय स्वाहा कृपया परिगृह्यताम् मध्ये अमृतपानीयं समर्पयामि आचारात् पुनः बोधयेत् ॐ प्राणाय स्वाहा ॐ प्राणाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा कृपया परिगृह्यताम् उत्तरापोषणं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि मुखारविन्दे आचमनीयजलं च समर्पयामि गण्डूष्टं च समर्पयामि फलताम्बूलं स्वर्णपुष्पदक्षिणां च समर्पयामि कर्पूरनीराजनादनिष्ये ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तौ च विश्वतस्पात् बाहुभ्यान्तमधिसम्पतत्रे विद्या वा पृथिवी जनयन् देवमेकः भूर्भुवस्सुवः कर्पूरमङ्गलनीराजनं समर्पयामि पुष्पैः देवाभिवन्दनं हस्तैर्देवाभिवन्दनं च कल्याणाय आत्माभिवन्दनं करं प्रक्षाल्य मन्त्रपुष्पाञ्जलिमादाय ॐ राजाभिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो दधातु कुबेराय वैष्णवानाय महाराजाय नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि प्रार्थना पुष्पाञ्जलिं समर्पयामि कृतेन अनेन पूजा आराधनेन आवाहिताः आदित्यादिनवग्रहदेवताः सपरिवारः महारुद्रः अष्टभञ्जनः हनुमांश्च प्रीयताम् ॐ तत्सत् ग्रहार्पणमस्तु अथ भैरव प्रार्थना तीक्ष्णदंष्ट्रमहाकाय कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यम् अनुज्ञान् दातुमर्हसि ॐ भूर्भुवः स्वः लं पृथिव्यात्मने नमः गन्धं समर्पयामि खम् आकाशात्मने नमः पुष्पाणि समर्पयामि यं वायुवात्मने नमः धूपमाग्रापयामि यं तेजोमयात्मने नमः दीपं समर्पयामि सर्वात्मने नमः समस्तपूजाराधनं समर्पयामि ॐ भूर्भुवः स्वः पंचोपचारपूजाराधनं च समर्पयामि अनेन पूजा आराधनेन आवाहितः दक्षिणदिशि भैरवः सुप्रीतः सुप्रसन्नः वरदो भवतु तत्सत् श्री ॐ अथ दुर्गां पूजयेत् विषं चक्रेण ॐ नमः शक्राय स्वाहा पड स्वाहा वायवीं विषं चक्रेण ॐ नमः शक्राय स्वाहा पड स्वाहा कौबेरीं विषं चक्रेण ॐ नमः शक्राय स्वाहा पड स्वाहा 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 अधरां विषं चक्रेण ॐ नमः शक्राय स्वाहा पड स्वाहा आकाशं दिशं चक्रेण ॐ नमः शक्राय स्वाहा पड स्वाहा अवान्तरदिशं चक्रेण ॐ नमो भगवते महासुदर्शनाय दीप्तज्वालाय सर्वतो रक्ष रक्षमां फलफलदुष्टग्रहनिग्रहसहस्रारं फट् स्वाहा इति दिग्बन्धः अथ ध्यानं हस्तेऽक्षतपुष्पानादाय ॐ जातवेदसे सुनमामसो ममराति यतो निदहाति वेदः सकलः परषदति दुर्गाणि विश्वानावेव सिद्धं दुरितात्यग्निः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः याष्टि स्वयं सुकृतिनां भवनेश्वरलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां मुदजना प्रभवस्य लज्जा तां त्वान्नता स्म परिपालयन्तीं
ॐ सुवः अर्बुदाम् आवाहयामि ॐ भूर्भुवः सुवः अर्बुदाम् आवाहयामि स्थापयामि सम्पूजयामि ॐ भूर्भुवः सुवः प्राणप्रतिष्ठां करिष्ये सहैव उपयतः अमृतिकर्णा भव सुप्रसन्ना भव वरदा भव व्याप्ता भव क्षमस्व सान्निध्यं कुरु स्वाहा स्वामिन् देवजगन्नाथ देव जगत्पदे सर्वदा प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु मूर्तावस्मिन् सन्निधिं सुगन्धे निर्मलं जलम् आचम्यतां मया दत्तं ग्रहाण परमेश्वरी भूर्भुवः सुवः मुखारविन्दे आचमनीयजलम् जलं च समर्पयामि अथ औपचारिकदर्शनस्नानम् सुनवामसोमकराति यतो निदहाति वेदः सनः परषदति दुर्गाणि विश्वानामेव सिद्धं दुरितात्यग्निः सतस्तात् सनः परषदि दुर्गाणि विश्वाक्षावद्देवो अतिदुरितात्यग्निः प्रत्नोषितमेद्यो अस्वरेषु धनाच्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वाप्स्वभ्यं च सौभगमायजस्व कोऽभिर्जुष्टमयुतो निषिद्धं भवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठाभि संवसानो वैष्णवीर्लोक इह आलयन्त ॐ भूर्भुवः सुवः महाभिषेकस्नानं समर्पयामि वस्त्रोपवस्त्राणि ॐ युवा सुवासाः परिवीतागाः सौश्रेयाः भवति जायमानमतलकीलासप्तवयं नयन्ति स्वादयो मनसा देवयन्तः वस्त्रोपवस्त्रे इव सचित्वरेर्वेरुतः पारयैष्णवः षधयः संवदन्ते सोमेन सह राज्ञाः यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसि समस्त सौभाग्यद्रव्याणि समर्पयामि अथ अष्टोत्तरनामावलिपूजनम् पुण्यकीर्त्यै नमः ॐ स्तुत्यै नमः ॐ विशालाक्ष्यै नमः ॐ गभीरायै नमः ॐ रूपान्वितायै नमः ॐ काललाज्यै नमः ॐ अनल्पसिद्ध्यै नमः ॐ कमलायै नमः ॐ पदमानसन्निध्यै नमः ॐ महासरस्वत्यै नमः ॐ सिद्धायै नमः ॐ योगिन्यै नमः ॐ मातङ्ग्यै नमः ॐ चण्डमुण्डधारिण्यै नमः ॐ दैत्यदानववासिन्यै नमः ॐ मेषज्योतिष्यै नमः परञ्ज्योतिषै नमः ॐ आत्मज्योतिषाय नमः ॐ सर्वज्योतिस्वरूपिण्यै नमः ॐ सहस्रमूर्त्यै नमः ॐ शर्वाण्यै नमः ॐ सूर्यमूर्तिस्वरूपिण्यै नमः ॐ आयुर्लक्ष्म्यै नमः ॐ विद्यालक्ष्म्यै नमः ॐ सर्वलक्ष्मीप्रदाय नमः ॐ विचक्षणायै नमः ॐ क्षीरार्णववासिन्यै नमः ॐ वागीश्वर्यै नमः ॐ वाक्सिद्ध्यै नमः ॐ अज्ञानज्ञागोचरायै नमः ॐ पाल्यै नमः ॐ परमकल्याण्यै नमः ॐ भानुमण्डलवासिन्यै नमः ॐ अव्यक्तायै नमः ॐ व्यक्तरूपायै नमः ॐ अव्यक्तरूपायै नमः ॐ अनन्तायै नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ऐं ह्रीं क्लीं
चामुण्डायै विचे ओम ऐं ह्रीं क्लीं चामुण्डायै विचे ओम ऐं ह्रीं क्लीं चामुण्डायै विचे ओम ऐं ह्रीं क्लीं चामुण्डायै विचे ओम ऐं ह्रीं क्लीं चामुण्डायै विचे ओम ऐं ह्रीं क्लीं चामुण्डायै विचे ओम ऐं ह्रीं क्लीं चामुण्डायै विचे ओम ऐं ह्रीं क्लीं चामुण्डायै विचे ओम ह्रीं क्लीं चामुण्डायै विचे ओम ऐं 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 ह्रीं क्लीं विचे ओम ऐं ह्रीं क्लीं चामुण्डायै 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 विचे ओम ओम ऐं ह्रीं क्लीं चामुण्डायै विचे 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 ओम ऐं ह्रीं क्लीं चामुण्डायै ऐं ह्रीं क्लीं चामुण्डायै विचे चामुण्डायै विचे ओम ऐं ह्रीं क्लीं चामुण्डायै क्लीं चामुण्डायै विचे ओम ऐं ह्रीं क्लीं चामुण्डायै विचे ओम चामुण्डायै विचे ओम ऐं ह्रीं क्लीं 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 चामुण्डायै विचे ओम ऐं ह्रीं क्लीं
ચામુંડાય વિજય એમ રીમ વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય ઓમ એમ રીમ ક્લીમ ચામુંડાય વિજય એમ રીમ ક્લીમ વિજય એમ રીમ ક્લીમ ચામુંડાય વિજય બે
रे भाई उतारू आरती रे मेरे भाई